शुभोदय गुरु प्रार्थना नमस्कार स्थिति ओंकारम त्रिवार गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम स्वस्ति। सूक्ष्म व्यायामं कुर्मः। उत्तिष्ठ। प्रथमं शिरः साक्षात् स्थापयित्वा नेत्रयोः व्यायामं कुर्मः। वामतः उपरि दक्षिणतः अधः। वामतः उपरि दक्षिणतः अधः। दक्षिणतः उपरि वामतः अधः। दक्षिणतः उपरि वामतः अधः। ग्रीवायाः वामतः शनैः दक्षिणभागपर्यन्तं दक्षिणतः वामतः दक्षिणपर्यन्तम् उपरि अधः उपरि अधः। ग्रीवायाः परिभ्रमणं वामतः दक्षिणपर्यन्तम् एकं द्वे त्रीणि चत्वारि पञ्च। विपरीतदिशि एकं द्वे त्रीणि चत्वारि पञ्च। हस्तद्वयस्य अङ्गुलीनामपि व्यायामः। एकं द्वे एकं द्वे एकं द्वे। मणिबन्धयोः अपि सविदिशि विपरीतदिशि भ्रमणं कुर्मः। हस्तद्वयस्यापि चालनं कुर्मः। उपरि अधः किञ्चित् दृढेन कुर्मः। एकं द्वे एकं द्वे। कटेः इदानीं परिभ्रमणं कुर्मः। एकं द्वे त्रीणि चत्वारि पञ्च। विपरीतदिशि एकं द्वे त्रीणि चत्वारि पञ्च। सापि उपरि कृत्वा पृष्ठतः अवनमनं कुर्मः। दीर्घश्वासं स्वीकृत्य त्यजन् पुरतः अवनमनं कुर्मः। एकं द्वे पृष्ठतः एकं पुरतः अवनमनं द्वे एकं द्वे। हस्तद्वयमपि पूर्वस्थितौ स्थापयामः। हस्तद्वयमपि कटेः उपरि स्थापयित्वा अर्ध उपवेशनं कुर्मः। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट
नव दश जान्वोः अधुना जान्वोः एकं द्वे त्रीणि चत्वारि पञ्च विपरीतदिशि एकं द्वे त्रीणि चत्वारि पञ्च वामपादस्य अङ्गुलीनामपि व्यायामः अङ्गुलीनां व्यायाममपि कुर्मः पार्ष्णेः परिभ्रमणमपि कुर्मः एकं द्वे दक्षिणपादस्य अङ्गुलीनामपि व्यायामः एकं द्वे पार्ष्णेः अपि एकं द्वे परिभ्रमणं कुर्मः अपि शिरसः उपरि स्थापयामः श्वासं स्वीकृत्य अङ्गुलीनाम् उपरि तिष्ठामः श्वासं स्वीकृत्य एकम् उपरि उत्तिष्ठामः अङ्गुलीनाम् उपरि त्यजन्तः अधः आगच्छामः एकं श्वासं त्यजन्तः द्वे पुनः एकम् अङ्गुलीनाम् उपरि उत्तिष्ठामः एकं द्वे विश्रान्तिः ध्यानस्थितिः नेत्रे निमीलयामः प्रशान्ततया श्वासस्य उपरि दृष्टिं सारयामः हस्तयोः घर्षणं कृत्वा नेत्रयोः उपरि स्थापयामः शनैः नेत्रे उन्मीलयामः इदानीं सूर्यनमस्कारान् कुर्मः उत्तिष्ठ सूर्यनमस्कारान् श्लोकसहितं मन्त्रसहितं च कुर्मः प्रथमं श्लोकान् वदामः ॐ आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते ॐ मित्राय नमः एकं प्रणामासनं द्वे हस्तोत्थानासनं त्रीणि पादहस्तासनं चत्वारि अश्वसञ्चालनासनं पञ्च पर्वतासनं षट् साष्टाङ्गनमस्कारः सप्त भुजङ्गासनम् अष्ट पर्वतासनं नव अश्वसञ्चालनासनं दश हस्तपादासनम् एकादश हस्तोत्थानासनं द्वादश प्रणामासनम् ॐ रवये नमः ओ द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश ॐ भास्कराय नमः
श्वासेन वयं मन्दं मन्दं कुर्मः 2 3 4 5 श्वासं त्यजामः 6 7 श्वासं स्वीकुर्मः 8 श्वासं त्यजामः 9 श्वासं स्वीकुर्मः 10 श्वासं मन्दं त्यजामः 11 श्वासं स्वीकुर्मः 12 त्यजामः मन्दं मन्दं त्यजामः शनैः अन्तिमचक्रं नमस्कारस्थितिः किञ्चित् वेगेन कुर्मः नमस्कारस्थितिः 2 3 4 5 6 7 8 9 10 11 12 विश्रान्तिः शवासनम् अथवा अमृतासनं वामतः परिभ्रम्य शयनं कुर्मः शयनं नाम निद्रां न कुर्मः पादद्वयमपि दूरे स्थापयामः हस्तौ अपि पार्श्वतः उभयतः शरीरम् उभयतः स्थापयामः श्वासस्य उपरि एव दृष्टिं सारयामः प्रशान्तचित्तेन भवामः श्वासं मन्दं मन्दं स्वीकुर्मः शनैः शनैः त्यजामः सम्पूर्णविश्रान्तिः शरीरे बुद्धौ च अन्यत् किमपि न चिन्तयामः प्रशान्ततया श्वासं परिशीलयामः शरीरे सर्वत्र श्वासं परिशीलयामः श्वास उपरि ध्यासः उत्थानसमये वामतः परिभ्रम्य शनैः उत्थाय उपविशामः वेगेन उत्थानं न कुर्मः हस्तद्वयस्य घर्षणं कृत्वा नेत्रयोः उपरि स्थापयामः इदानीं विविध आसनानि वयं कुर्मः उपविश्य आसनानि उत्थाय आसनानि अनेकविधानि आसनानि सन्ति विशिष्य करोना समये रोगनिरोधक रोगनिवारण शक्तिवर्धक आसनानि अहं दर्शयामि आसनेषु एकम् आसनं भुजङ्गासनं शयित्वा करणीयं भवति अहम् इदानीं भुजङ्गासनं दर्शयामि भुजङ्गासनस्य स्थितिः अस्ति पश्यन्तु वक्षस्थलम् उभयतः हस्तौ द्वौ स्थापयामः नाभितः उपरितनभागम् उपरि आकर्षयामः शिरः अपि साक्षात् स्थापयामः यावत् शक्तिः कटितः उपरितनभागमेव स्थापयामः पुनः अधः आनयामः पुनरेकवारं शनैः श्वासं स्वीकुर्वन्तः उपरि आकर्षयामः कटितः उपरितनभागमेव वयम् आकर्षयामः शनैः श्वासं त्यजन्तः पूर्वतनस्थितिम् आगच्छामः इदानीं मकरासनं विश्रान्तिस्थितिः पादद्वयमपि दूरं स्थापयामः हस्तौ द्वौ अपि एवं द्वयोः उपरि शिरः स्थापयित्वा तिष्ठामः मकरासनं श्वासस्य उपरि दृष्टिः सारणीया पश्चात् वयं धनुरासनं कुर्मः हस्तद्वयेन पादौ गृह्णीमः वयं तत्र वक्षस्थलतः भागं धनुः इव उपरि कुर्मः आकर्षयामः मन्दं मन्दं कुर्मः अधः पुनः सामान्यस्थितिः पुनरेकवारं हस्तद्वयेन पादौ गृहीत्वा
वाक्षस्थल उपरितन भागं तथा धनु इव कुर्मः, आकर्षयामः। मन्दं कुर्मः, शनैः शनैः कुर्मः। पुनः अधः सामान्यस्थितिः। विश्रान्तिस्थितिः। विश्रान्तिस्थितौ पादद्वयं दूरे भवति, हस्तयोः उपरि शिरः भवति। इदानीं वयं सर्वाङ्गासनं कुर्मः। सर्वाङ्गानस्थितिः। पादद्वयं समीपं कुर्मः। पादद्वयमपि उपरि कुर्मः। कटिं हस्तद्वयेन उत्थाप्य तथा वयं स्थापयामः। वेगेन न करणीयं। पुनः शनैः अधः कुर्मः। पुनः कटेः उपरि हस्तद्वयं स्थापयित्वा एवं पादद्वयमपि उपरि कुर्मः। श्वासं मन्दं मन्दं स्वीकुर्मः, वेगेन श्वासं न स्वीकुर्मः। पुनः शनैः अधः स्थापयामः। विश्रान्तिस्थितिः। श्वासस्य नियन्त्रणं कुर्मः। वेगेन श्वासं न स्वीकुर्मः, वेगेन न त्यजामः। श्वासस्य उपरि दृष्टिं सारयामः। श्वासं दीर्घं स्वीकुर्मः, पुनः त्यजामः। इदानीं हलासनं पश्यामः। हलासनं पादद्वयमपि एकत्र पुटीकृत्वा स्थापयामः। पुटीकृत्वा पुनः कटेः मध्यभागं हस्तद्वयेन उत्थाप्य पादद्वयमपि शिरसः उपरि पादद्वयं पृष्ठतः शिरसः पृष्ठतः नयामः। पुनः उपरि आनयामः। मन्दं पुनः सामान्यस्थितिम् आनयामः। यावच्छक्तिः पादद्वयमपि पृष्ठतः शिरसः पृष्ठतः नेतुं प्रयत्नं कुर्मः। पुनः एकवारं पादद्वयमपि शिरसः पृष्ठतः यावत् शक्तिः, सर्वे कर्तुं न शक्नुवन्ति, यावत् पर्यन्तं कर्तुं शक्यते तावत् पर्यन्तं, किन्तु वेगः मास्तु आसनकरणसमये। पादस्थापनमपि वेगेन वयम् अधः न स्थापयामः, मन्दं मन्दं वयं स्थापयामः। विश्रान्तिस्थितिः। प्रशान्ततया दीर्घश्वासं कुर्मः, पुनः मन्दं मन्दं त्यजामः। विश्रान्तिस्थितिः। उत्थानसमये वामतः उत्थाय उपवेष्टव्यं भवति। क्रियमाणेषु आसनेषु एकम् आसनं वज्रासनं। वज्रासने अपि प्रथमम् अर्ध उष्ट्रासनम्। इदम् आसनं कण्ठस्य वेदनां निवारयति, थैराइड् समस्यायाः अपि परिहारं करोति। अर्ध उष्ट्रासनम्। इदानीम् अर्ध उष्ट्रासनम् अहं दर्शयामि। वज्रासने उपविशामः, जानुः उपरि उत्तिष्ठामः, हस्तौ द्वौ अपि कटेः उपरि स्थापयामः, पृष्ठतः अवनमनं कुर्मः शनैः यथाशक्ति। श्वासं शनैः शनैः त्यजन्तः सामान्यस्थितिं प्रति आगच्छामः। पुनः श्वासं स्वीकुर्मः, पृष्ठतः अवनमनं कुर्मः यथाशक्ति। शनैः शनैः श्वासं त्यजन्तः सामान्यस्थितिं प्रति आगच्छामः। पुनः वज्रासनं प्रति आगत्य उपविशामः। इदम्
अर्ध उष्ट्रासनम्। इदानीं द्वितीयम् आसनम् उष्ट्रासनं। पुनः जानुहोः उपरि तिष्ठावः। वामहस्तः वामपादस्य उपरि, दक्षिणहस्तः दक्षिणपादस्य उपरि स्थापयावः। पृष्ठतः अवनमनं कुर्मः। शरीरस्य किञ्चित् आकर्षणं कुर्मः यथाशक्ति। शनैः शनैः हस्तोद्वौ पुरतः सामान्यस्थितिम् आनयावः। पुनः एकवारं कुर्मः। वामहस्तः वामपादस्य उपरि, दक्षिणहस्तः दक्षिणपादस्य उपरि। शरीरस्य आकर्षणं भवति पृष्ठतः। पुनः सामान्यस्थितिं प्रति आगच्छामः। पुनः वज्रासनं प्रति आगत्य उपविशामः। शनैः शनैः कुर्मः। इदानीं वयं वृक्षासनं कुर्मः। वृक्षासनस्थितिः। वामपादं दक्षिणपादस्य ऊरुभागे स्थापयामः। हस्तद्वयस्य नमस्कारस्थितिः भवति। उपरि स्थापयामः। हस्तद्वयम् आकाशं पश्यति। कटिभागं कटेः उपरि पश्यति। पुनः नमस्कारस्थितिः। पादम् अधः स्थापयामः। इदानीं दक्षिणपादं वामपादस्य ऊरुभागे स्थापयामः। हस्तद्वयस्य नमस्कारस्थितिः। उपरि आकर्षयामः। नमस्कारस्थितिः। पादम् अधः स्थापयामः। पुनरेकवारं कुर्मः। वामपादं पुनः दक्षिणपादस्य ऊरुभागे स्थापयामः। उपरि आकर्षयामः। कटेः उपरि भागम् आकर्षयामः। पादम् अधः स्थापयामः। अन्तिमपर्यायं कुर्मः। दक्षिणपादं वाम ऊरुभागे स्थापयामः। उपरि आकर्षयामः। नमस्कारस्थितिः। पादम् अधः स्थापयामः। विश्रान्तिस्थितिः। प्राणायामः शरीरे रोगनिरोधकशक्तिं वर्धयति। प्रथमं भस्त्रिका प्राणायामः। वज्रासने भवामः। श्वासं स्वीकुर्मः। प्रति सेकंड मध्ये श्वासं त्यजामः। हस्तौ उपरि कुर्मः। त्यजनसमये वेगेन त्यजामः। विंशतिवारं कुर्मः। कपालभाति प्राणायामः। हस्तद्वयं ध्यानमुद्रायां भवति। एकवारं श्वासं स्वीकुर्मः। 6 वारं बहिः त्यजामः। उदरं कम्पते। उदरस्य कम्पनं शनैः शनैः कुर्मः। 6 वारं कुर्मः। एवं 6 वारं कुर्मः। करणानन्तरं स्थगयामः। एवं प्रतिनिमिषे 6 वारं कर्तुं शक्यते। केचन 5 निमेषपर्यन्तं कुर्वन्ति। अधिकाधिकम् अर्धघण्टापर्यन्तं कर्तुं शक्यते। कपालभाति प्राणायामः। अनुलोम विलोम प्राणायामः। वामहस्तः मुद्रास्थितौ भवति। दक्षिणहस्तेन प्राणायामं कुर्मः। अंगुष्ठेन दक्षिणनासिकभागं पिधाय वामनासिकभागेन दीर्घश्वासं स्वीकुर्मः। दक्षिणभागेन त्यजामः। दक्षिणभागेन श्वासं स्वीकृत्य वामनासिकभागेन त्यजामः। श्वासस्वीकरणसमये शिरः उपरि कुर्मः। त्यागसमये अधः कुर्मः।
उपरि श्वासस्वीकरणसमये त्यजनसमये अधः। एतं प्राणायामं मन्दं मन्दं कुर्मः, वेगः नास्ति। भ्रामरी प्राणायामः अंगुष्ठद्वयं कर्णयोः उपरि, तर्जनीद्वयं ललाटस्य उपरि, मध्यमद्वयं कर्णयोः उपरि, अनामिकाद्वयं नासिकायाः उपरि, अधः कनिष्ठिकाद्वयं भवति। श्वासं स्वीकृत्य कण्ठतः ध्वनिं कुर्मः। उद्गीता प्राणायाम। प्राणायामः हस्तौ द्वौ ऊर्वोः उपरि भवतः मेरुदण्डः साक्षात् भवति। शांति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वे जना सुखिनो भवन्तु, समस्तलोका सुखिनो भवन्तु। धन्यवाद।